ओम नमो भगवते वासुदेवाय। अथ कदर्योपाख्याने सप्तविंशोऽध्यायः। श्रीनारायण उवाच। इत्युक्त्वा विरतं राजा मुनीश्वरमनीनमत् अपूजयत् ततो भक्त्या सपत्नीको मुदान्वितः। उररीकृत्य तत्पूजाम् आशीर्वादमुदीरयत्। स्वस्ति तेस्तु गमिष्यामि सरयूं पापनाशिनीम्। आवयोर्वदतोरेवं सायंकालोऽधुनाभवत्। इत्युक्त्वा जगामैव वाल्मीकिर्मुनिसत्तमः। आसीमान्तमनुव्रज्य राजाप्यागतवान् गृहम्। आगत्य स्वप्रियामाह सुन्दरीं गुणसुन्दरीम्। दृढधन्वोवाच। अयि सुन्दरि संसारे ह्यसारे किं सुखं नृणाम्। रागद्वेषादिषट्शत्रौ गन्धर्वनगरोपमे। कृमिविड्भस्मरूपेऽस्मिन् देहे मे किं प्रयोजनम्। वातपित्तकफोद्रेक मलमूत्रासृगाखुले। अध्रुवेण शरीरेण ध्रुवमावर्जयितुं वने। अध्रुवेण शरीरेण ध्रुवमर्जयितुं वने। गमिष्यामि वरारोहे संस्मरन् पुरुषोत्तमम्। तदा कर्ण्यप्रिया प्राह साध्वी सा गुणसुन्दरी। विनयावनता भूत्वा बद्धाञ्जलिपुटा शुचा। गुणसुन्दर्युवाच। अहमप्यागमिष्यामि त्वयैव सह भूपते। पतिव्रतानां स्त्रीणां तु पतिरेव हि दैवतम्। पत्यौ गते तु या नारी गृहे तिष्ठति सौनवे। स्नुषाधीना तु सा नारी शुनीव परवेश्मनि। मितं पिता ददात्येव मितं भ्राता मितं सुतः। अमितस्य प्रदातारं भर्तारं कानु न व्रजेत्। ऊरीकृत्य प्रिया वाक्यं सुतं राज्येऽभिषिच्य च। सह पत्न्या ययौ शीघ्रम् अरण्यं मुनिसेवितम्। हिमाचल समीपे च गङ्गामासाद्य दम्पती। त्रिकालं चक्रतुः स्नानं सम्प्राप्ते पुरुषोत्तमे। पुरुषोत्तमं समासाद्य विधिना तत्र नारद। तपस्तेऽपि सपत्नीकः संस्मरन् पुरुषोत्तमम्। ऊर्ध्वबाहुर्निरालम्बः पादाङ्गुष्ठेन संस्थितः। नभो दृष्टिर्निराहारः श्रीकृष्णं तमजीजपत्। एवं व्रतविधौ तस्य तस्थुषश्च तपोनिधे। सेवाविधौ प्रपन्नासीन् महिषी सा पतिव्रता। एवं कृतवतस्तस्य सम्पूर्णे पुरुषोत्तमे। विमानमागमत्तत्र किङ्किणी जालमण्डितम्। पुण्यशीलसुशीलाभ्यां सेवितं सहसा गतं। तद्दृष्ट्वा विस्मयाविष्टः सपत्नीको महामहीमतिः। सपत्नीको महीपतिः। अनीनमद्विमानस्थौ पुण्यशीलसुशीलकौ। ततस्तौ तं सपत्नीकं विमानं निन्यतुर्नृपम्। विमानमधिरुह्याथ सपत्नीको नराधिपः। गोलोकं गतवान् शीघ्रं दिव्यं धृत्वा वपुर्नवम्। एवं तप्त्वा तपो राजा मासे श्रीपुरुषोत्तमे। निर्भयं लोकमासाद्य मुमोद हरिसन्निधौ। पतिव्रता च तत्पत्नी सापि तल्लोकमाययौ। पुरुषोत्तमे तपस्यन्तं संसेव्य निजवल्लभम्। श्रीनारायण उवाच। वर्णयामि किमद्याहम् यदेकरसनाममो पुरुषोत्तमसमं किञ्चिन् नास्ति नारदभूतले। सहस्रजन्म तप्तेन तपसा यन्न गम्यति
तत्फलं गम्यते पुंभिः पुरुषोत्तमसेवनात्। व्याजतोऽपि कृते तस्मिन् मासे श्रीपुरुषोत्तमे उपवासेन दानेन स्नानेन च जपादिना कोटिजन्म कृतानेक पापराशिर्लयं व्रजेत् यथा शाखा मृगस्याशु त्रिरात्रस्नानमात्रतः। अजानतोऽपि दुष्टस्य प्राक्तनानां कुकर्मणां संचयो विलयं यातु मासे श्रीपुरुषोत्तमे। सोऽपि दिव्यं वपुर्धृत्वा विमानमधिरुह्य च अगमद्दिव्यगोलोकं जरामृत्युविवर्जितम्। अतः श्रेष्ठतमो मासः सर्वेभ्यः पुरुषोत्तमः। दुष्टं शाखामृगं योऽसौ व्याजेनापि हरिं नयेत्। अहो मूढा न सेवन्ते मासं श्रीपुरुषोत्तमं। ते धन्याः कृतकृत्यास्ते तेषां च सफलो भवः। पुरुषोत्तममासं ये सेवन्ते विधिपूर्वकम् स्नानदानजपैर्होमैरुपोषणपुरस्सरैः। सर्वार्थसाधनं वेदे मानुषं जनरुच्यते। अयं शाखा मृगोऽप्यद्धा मुक्तो यद्व्याजसेवनात्। नारद उवाच सर्वार्थसाधनं वेदे मानुषं जनुरुच्यते। अयं शाखा मृगोऽप्यद्धा मुक्तो यद्व्याजसेवनात्। तद्वदस्व कथामेतां सर्वलोकहिताय मे। कुत्रासौ कृतवान् स्नानं त्रिरात्रं तपसां निधे। कोऽसौ कपिः किमाहारः कुत्र जातः क्व चावसत्। व्याजेन तस्य किं पुण्यं जातं श्रीपुरुषोत्तमे। तत्सर्वं विस्तरेणैव मह्यं शुश्रूषवे वद। न तृप्तिर्जायते त्वत्तः शृण्वतो मे कथामृतम्। श्रीनारायण उवाच कश्चित् केरलदेशीयो द्विजः परमलोलुपः नित्यं धनक्षये दक्षः सर्गेव धनप्रियः। लोके कदर्य इत्याख्यां गतस्तेनैव कर्मणा चित्रशर्मा पुरा नाम तस्यासीत् पितृकल्पितं। सदन्नं च सुवस्त्रं च न भुक्तं तेन कुत्रचित्। न स्वाहा न स्वधा वापि कृता तेन कुबुद्धिना। यशोऽर्थेन कृतं किञ्चित् पोष्यवर्गो न पोषितः। सर्वं भूमिगतं चक्रे धनमन्याय सञ्चितम्। न माघे तिलदानं च कृतं तेन कदाचन। कार्तिके दीपदानं च ब्राह्मणानां च भोजनम्। वैशाखे धान्यदानं च व्यतिपाते च काञ्चनम्। वैधृतौ राजतं दानं सर्वदानान्यमुनि च। रविसंक्रमणे काले न दत्तानि कदाचन। चन्द्रसूर्योपरागे च न जप्तं न हुतं क्वचित्। अविवदद्दीनवाचं सर्वत्राश्रुपरिप्लुतः। वर्षवातातपक्लिष्टः कृशः श्यामकलेवरः। चचार धनलोभेन मूढधीर्भूतले सदा। कोऽपि यच्छतु यत्किञ्चित् पामराय मुहुर्वदन्। सगोदोहनमात्रं हि कुत्रापि स्थातुमक्षमः। लोकधिक्कारसन्दग्धो बभ्रामोद्विग्नमानसः। तन्मित्रं वाटिकानाथः कश्चिदासीद् वनेचरः। सतं निवेदयामास स्वदुःखं संहृदन्मुहुः। तिरस्कुर्वन्ति मां नित्यं पुटभेदनवासिनः। अतस्तत्र मया स्थातुं न शक्यं पुटभेदने। इत्येवं वदतस्तस्य कदर्यस्य द्विजन्मनः। अतिदीनतरां वाचम् आकर्ण्य कृपया प्लुतः। मालाकारः प्रपन्नं तं
दीनं मत्वा करोद्दयां हे कदर्य त्वमत्रैव वाटिकायां वसाधुना। मालाकारवचः श्रुत्वा कदर्यः सर्वनागरैः तिरस्कृतः स तद्वाटीम् अध्युवास मुदायुतः। नित्यं तन्निकटस्थायि तदाज्ञा परिपालकः तेन वाटीपतिस्तस्मिन् विश्वासमकरोत् दृढम्। अतिविश्वस्तचित्तेन तस्मिन् स वाटिकापतिः तमेवाचीकरद विप्रं स्वकल्पं वाटिकापतिम्। ततः सर्वात्मभावेन ममायमिति निश्चयात् विहाय वाटिका चिन्तां सिषेवे राजमन्दिरम्। राजद्वारे सदा कार्यं तस्यात्यन्तमभिभवत् पराधीनतया चासौ वाटिकां न जगामः। तत्फलानि कदर्यस्तु जघास निर्भरं मुदा व्यक्रीणतावशिष्टानि लोभेनातीव दुर्बलः। अगृह्णात् द्रविणं तज्जं सर्वं स्वयमशङ्कितः यदा पृच्छदवनाधीशस्तदग्रे विवदन् मृषा। भ्रामं भ्रामं च नगरं याचं याचं च भैक्षकं घासं घासं दिवारात्रौ परिचर्यामि ते वनं। तथाप्यस्य फलान्यासन् मासं गच्छन्ति पक्षिणः पश्यास्नन्तो मया केचित् नाशिताः खचराभृशं। तेषां मांसानि पक्षाणि पतितानि हि सर्वतः तद्दृष्ट्वातीव विश्वस्य जगाम वाटिकापतिः। एवं प्रवर्तमानस्य जग्मुर्वर्षाणि दुर्मतेः सप्ताशीतिः कदर्यस्य जराजर्जरितस्ततः। ममारमूढधीस्तत्र नैवापवह्नि वा दारुणी नाभुक्तं क्षीयते पापम् इति वेदविदो वदन्। तस्माच्चाह प्रकुर्वाणो मुद्गराघात पीडितः अजीगमन् महामार्गं कृच्छ्रेणाति विभीषणम्। स्मरन् पूर्वकृतं कर्म प्रलपन बुद्बुदाक्षरम् अहो मे पश्यता ज्ञानं कदर्यस्य च दुर्मतेः। आसाद्य मानुषं देहं दुर्लभं त्रिदशैरपि खण्डेऽस्मिन् भारते पुण्ये कृष्णसार मृगान्विति। किं कृतं धनलोभेन व्यर्थं नीतं जनुर्मया तद्धनं तु पराधीनं चिरकालार्जितं मया। किं करोमि पराधीनः कालपाशावृतोऽधुना मानुषं जनुरासाद्य न किञ्चित् कृतवान् शुभम्। न दत्तं न हुतं वह्नौ न तप्तं हिमगह्वरे न गाङ्गं सेवितं तोयं माघे मकरगे रवौ। उपवासत्रयं चान्ते न कृतं पुरुषोत्तमे न कृतं कार्तिके प्रातः स्नानं सतारकागणम्। न पुष्टश्च मया देहो मानुषः पुरुषार्थदः अहो मे सञ्चितं द्रव्यं स्थितं भूमौ निरर्थकम्। जीवो जीवनपर्यन्तं क्लेशितो दुष्टबुद्धिना कदाचिज्जाठरो वह्निर्नान्नैर्निर्वापितो मया। नापि सदवसनाच्छन्नः स्वदेहः पर्वणि क्वचित् न ज्ञातयो बान्धवाश्च स्वजना न स्वसा अपि। जामाता च सुता वापि पिता मातानुजास्तथा पतिव्रतापि गृहिणी ब्राह्मणा नैव तोषिता। मिष्ठान्नैरेकवारं च तर्पिता न मया क्वचित् एवं विलपमानं तं निन्युः कीनाशसन्निधिम्। तं दृष्ट्वा चित्रगुप्तस्तु विलोक्यैतच्छुभाशुभम् अवोचत् स्वामिनं धर्मं
कदर्यूयं द्विजाधमः न किंचित् सुकृतं त्वस्य धनलुब्धस्य दुर्मतेः असावचीकरत् पापं पुष्कलं वाटिका स्थितः अचूचुरत्फलान्यद्ध विश्वस्तो वाटिका पतेः ततो जघासतान्येव पक्वानि यानि यानि च व्यक्रीणादवशिष्टानि धनलोभेन दुर्मतिः फलचौर्यकृतं पापं विश्वासघातजं परम् एतत्पापद्वयं चास्मिन्नत्युग्रं वर्तते प्रभो अन्यान्यपि च पापानि सन्त्यस्मिन् विविधानि च इत्थं निशम्य विधिनन्दन चित्रगुप्त वाक्यं क्रुधा प्रबलया प्लुत धर्मराजः आहैषयातु कपि जन्म सहस्रकृतो विश्वासघातकृतिजं फलमस्य पश्चात्। इति श्री बृहन्नारदीय पुराणे पुरुषोत्तममास माहात्म्ये श्रीनारायण नारद संवादे कदर्योपाख्याने सप्तविंशोऽध्यायः। श्री पुरुषोत्तमार्पणमस्तु।